ॐ नमो भगवते वासुदेवाय। परीक्षिदुवाच रजस्तमस्वभावस्य ब्रह्मन् वृत्रस्य पाप्मनः नारायणे भगवति कथमासीदृढामतिः देवानां शुद्धसत्त्वानां ऋषीणां चामलात्मनां भक्तिर्मुकुन्दचरणेन प्रायेणोपजायते। रजोभिः समसङ्ख्याताः पार्थिवैरिह जन्तवः तेषां ये केचनेहन्ते श्रेयो वै मनुजादयः प्रायो मुमुक्षवस्तेषां केचनैव द्विजोत्तमा मुमुक्षूणां सहस्रेषु कश्चिन्मुच्येत सिद्ध्यति। मुक्तानामपि सिद्धानां नारायणपरायणः सुदुर्लभः प्रशान्तात्मा कोटिष्वपि महामुने वृत्रस्तु स कथं पापः सर्वलोकोपतापनः इत्थं दृढमतिः कृष्ण आसीत् सङ्ग्रामवुल्बणे। अत्र नः संशयो भूयाञ्छ्रोतुं कौतूहलं प्रभो यः पौरुषेण समरे सहस्राक्षमतोषयत्। सूत उवाच परीक्षितोऽथ सम्प्रश्नं भगवान् बादरायणिः निशम्य श्रद्दधानस्य प्रतिनन्द्य वचोऽब्रवीत्। श्रीशुक उवाच शृणुष्वावहितो राजन्नितिहासमिमं यथा श्रुतं द्वैपायनमुखान्नारदाद्देवलादपि आसीद्राजा सार्वभौमः शूरसेनेषु वै नृपा चित्रकेतुरिति ख्यातो यस्यासीत् कामधुङ्मही तस्य भार्या सहस्राणां सहस्राणि दशाभवन् सान्तानि कश्चापि नृपो न लेभेतासु सन्ततिं रूपौदार्यवयो जन्म विद्यैश्वर्यश्रियादिभिः सम्पन्नस्य गुणैः सर्वैश्चिन्तावन्ध्यापतेरभूत्। न तस्य सम्पदः सर्वा महिष्यो वामलोचनाः सार्वभौमस्य भूश्चेयमभवन् प्रीतिहेतवः तस्यैकदा तु भवनमङ्गिरा भगवान् ऋषिः लोकाननुचरन्नेतानुपागच्छद्यदृच्छया तं पूजयित्वा विधिवत् प्रत्युत्थानार्हणादिभिः कृतातिथ्यमुपासीदत्सुखासीनं समाहितः महर्षिस्तमुपासीनं प्रश्रयावनतं क्षितौ प्रतिपूज्य महाराज समाभाष्येदमब्रवीत्। अंगिरा उवाच अपि तेनामयं स्वस्ति प्रकृतीनां तथात्मनः यथा प्रकृतिभिर्गुप्तः पुमान् राजापि सप्तभिः आत्मानं प्रकृतिष्वद्धा निधाय श्रेय आप्नुयात् राज्ञा तथा प्रकृतयो नरदेवाहिताधयः अपि दाराः प्रजामात्या भृत्या श्रेण्योऽथ मन्त्रिणः पौराजानपदा भूपा आत्मजावशवर्तिनः यस्यात्मानुवशश्चेत् स्यात् सर्वे तद्वशगायिमे लोकाः सपालायच्छन्ति सर्वे बलिमतन्द्रिताः आत्मनः प्रीयतेनात्मा परतस्वत एव वा लक्षये लब्धकामं त्वां चिन्तया शबलं मुखम् एवं विकल्पितो राजन् विदुषा मुनिनापि सह प्रश्रयावनतोऽभ्याह प्रजाकामस्ततो मुनिम्। चित्रकेतुरुवाच भगवन् किन्न विदितं तपोज्ञानसमाधिभिः योगिनां ध्वस्तपापानां बहिरन्तः शरीरिषु
तथापि पृच्छतो ब्रूयां ब्रह्मन्नात्मनि चिन्तितं भवतो विदुषश्चापि चोदितस्त्वदनुज्ञया लोकपालैरपि प्रार्थ्याः साम्राज्यैश्वर्यसम्पदः न नन्दयन्त्यप्रजं मां क्षुत्रुट्काममिवापरे ततः पाहि महाभागपूर्वैः सह गतन्तमः यथा तरेमदुस्तारं प्रजया तद्विधेहिनः श्रीशुक उवाच इत्यर्थितः स भगवान् कृपालुर्ब्रह्मणः सुतः श्रपयित्वा चरुन्त्वाष्ट्रं त्वष्टारमयजद्विभुः ज्येष्ठा श्रेष्ठा च या राज्ञो महिषीणां च भारत नाम्ना कृतद्युतिस्तस्यै यज्ञोच्छिष्टमदाद्विजः अथाह नृपतिं राजन् भवितैकस्तवात्मजः हर्षशोकप्रदस्तुभ्यमिति ब्रह्मसुतो ययौ सापि तत्प्राशनादेव चित्रकेतोरधारयत् गर्भं कृतद्युतिर्देवी कृत्तिकाग्नेरिवात्मजम् तस्या अनुदिनं गर्भः शुक्लपक्षयिवोडुपः ववृधे शूरसेनेश तेजसा शनकैर्नृप अथ काल उपावृत्ते कुमारः समजायत जनयन् शूरसेनानां शृण्वतां परमां मुदम् हृष्टो राजा कुमारस्य स्नातः शुचिरलङ्कृतः वाचयित्वा शिशो विप्रैः कारयामास जातकम् तेभ्यो हिरण्यं रजतं वासांस्याभरणानि च ग्रामान् हयान् गजान् प्रादाद्धेनूनामर्बुदानि षट् ववर्षकाममन्येषां पर्जन्य इव देहिनां धन्यं यशस्यमायुष्यं कुमारस्य महामनाः कृच्छ्रलब्धेऽथ राजर्षेस्तनयेनुदिनं पितुः यथा निःस्वस्य कृच्छ्राप्ते धने स्नेहोऽन्ववर्धत मातुस्त्वतितरां पुत्रे स्नेहो मोहसमुद्भवः कृतद्युते सपत्नीनां प्रजाकामज्वरोऽभवत् चित्रकेतोरतिप्रीतिर्यथा दारे प्रजावती न तथान्येषु संजज्ञे बालं लालयतोऽन्वहम् ताः पर्यतप्यन्नात्मानं गर्हयन्त्योऽभ्यसूयया आनपत्येन दुःखेन राज्ञो नादरणेन च धिगप्रजां स्त्रियं पापां पत्युश्चागृहसम्मतां सुप्रजाभिः सपत्नीभिर्दासीमिव तिरस्कृताम् दासीनां को नु सन्तापः स्वामिनः परिचर्यया अभीक्ष्णं लब्धमानानां दास्यादासीव दुर्भगाः एवं सन्दह्यमानानां सपत्न्याः पुत्रसम्पदा राज्ञो सम्मतवृत्तीनां विद्वेषो बलवानभूत् विद्वेषनष्टमतयस्त्रियो दारुणचेतसः गरन्ददुःकुमाराय दुर्मर्षा नृपतिं प्रति कृतद्युतिरजानन्ती सपत्नीनामघं महत् सुप्त एवेति सञ्चिन्त्य निरीक्ष्य व्यचरद्गृहे शयानं सुचिरं बालमुपधार्य मनीषिणी पुत्रमानय मे भद्रे इति धात्रीमचोदयत् सा शयानमुपव्रज्य दृष्ट्वा चोत्तारलोचनं प्राणेन्द्रियात्मभिस्त्यक्तं हतास्मीत्यपतद्भुवि तस्यास्तदाकर्ण्यभृशातुरं स्वरं घ्नन्त्याः कराभ्यामुरौच्चकैरपि प्रविश्य राज्ञी त्वरयात्मजान्तिकन्ददर्श बालं सहसामृतं सुतम् पपात भूमौ परिवृद्धया शुचा मुमोह विभ्रष्टशिरोरुहाम्बरा
ततो नृपान्तः पुरवर्तिनो जना नराश्च नार्यश्च निशम्य रोदनम् आगत्य तुल्यव्यसनाः सुदुःखितास्ताश्च व्यलेकं रुरुदुः कृतागसः श्रुत्वामृतं पुत्रमलक्षितान्तकं विनष्टदृष्टिप्रपतन् स्खलन् पथि स्नेहानुबन्धैधितयाशु चाभृशं विमूर्च्छितो न प्रकृतिर्द्विजैर्वृतः पपात बालस्य सपादमूले मृतस्य विस्रस्तशिरोरुहाम्बरः दीर्घं श्वसन् बाष्पकलोपरोधतो निरुद्धकण्ठो न शशाक भाषितुम् पतिन्निरीक्ष्योरुषुचार्पितं तदामृतं च बालं सुतमेकसन्ततिम् जनस्य राज्ञी प्रकृतेश्च हृद्रुजं सती दधाना विललापचित्रधा स्तनद्वयं कुङ्कुमगन्धमण्डितं निषिञ्चते साञ्जनबाष्पबिन्दुभिः विकीर्यकेशान् विगलत्स्रजः सुतं शुशोच चित्रं कुररीव सुस्वरम् अहो विधातस्त्वमतीव बालिशो यस्त्वात्मसृष्ट्यप्रतिरूपमीहसे परेऽनुजीवत्यपरस्य या मृतिर्विपर्ययश्चेत्त्वमसि ध्रुवः परः न हि क्रमश्चेदिह मृत्युजन्मनोः शरीरिणामस्तु तदात्मकर्मभिः यस्नेहपाशो निजसर्गवृद्धजे स्वयं कृतस्ते तमिमं विवृश्यसि त्वन्तातनार्हसि च मां कृपणामनाथान् त्यक्तुं विचक्ष्व पितरं तव शोकतप्तम् अञ्जस्तरेम भवता प्रजदुस्तरं यध्वान्तन्न याह्यकरुणेन यमेन दूरम् उत्तिष्ठता तत इमे शिशवो वयस्यास्त्वामाह्वयन्ति नृपनन्दनसंविहर्तुम् सुप्तश्चिरं ह्यशनया च भवान् परीतो भुङ्क्ष्वस्तनं पिब शुचो हरनः स्वकानाम् नाहन्तनोज ददृशे हतमङ्गलाते मुग्धस्मितम् उदितवीक्षणमाननाब्जम् किं वा गतोऽस्य पुनरन्वयमन्यलोकं नीतो घृणेन न शृणोमि कलागिरस्ते श्रीशुक उवाच विलपन्त्यामृतं पुत्रमिति चित्रविलापनैः चित्रकेतुर्भृशन्तप्तो मुक्तकण्ठोरुरोदः तयोर्विलपतोः सर्वे दम्पत्योस्तदनुव्रताः रुरुदुस्म नरानार्यः सर्वमासीदचेतनम् एवं कश्मलमापन्नन्नष्टसंज्ञमनायकम् ज्ञात्वाङ्गिरा नाम मुनिराजगाम स नारदः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुविलापो नाम चतुर्दशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।